ओम श्री गुरुभ्यो नमः। हरि ओम नेत्राजन्यः। ओम केशवाय स्वाहा, नारायणाय स्वाहा, माधवाय स्वाहा, गोविंदाय नमः, विष्णुवे नमः, मधुसूदनाय नमः, त्रिविक्रमाय नमः, पावनाय नमः, श्रीधराय नमः, ऋषिकेशाय नमः, पद्मनाभाय नमः, दामोदराय नमः, संकर्षणाय नमः, वासुदेवाय नमः, प्रद्युम्नाय नमः, अनिरुद्धाय नमः, पुरुषोत्तमाय नमः, दाक्षिणाय नमः, नारसिंहाय नमः, शताय नमः, जनार्दनाय नमः, उपेन्द्राय नमः, हरये नमः, विष्णुब्रह्मणे नमः, उत्तिष्ठन्तु भद्रशाचाः ये देवं बालकाः ये ते क्षमविरोधिनां ब्रह्मकर्मसमारभे त्वं भोः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापो ज्योतिरसमृतं ब्रह्म भूर्भुवस्सुरं श्रीभगवदाग्नेय भगवत्रीतिरुंसुवेशोपने द्वितीयमुहूर्ते श्रीमहाविष्णोराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतनन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोर् दक्षिण दिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकधनमन्त्री शुभकृतनाम संवत्सरे शुभपक्षे शुभततो शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुण विशेषं विशिष्टायामस्यां शुभदत यजमानस्य गोत्रस्य नन्दस्य गौतमस्य गोत्रस्य गोपालाचरणं सत्यवतिनन्दस्य यामिनीनन्दस्य दामिनीनन्दस्य सहकुटुम्बानां गौतमस्य गोत्रस्य मदामाचरणन्दस्य लक्ष्मीनरसिंहानन्दस्य सहकुटुम्बानां गौतमस्य गोत्रस्य कृष्णमाचरणन्दस्य सूर्यमणिनन्दस्य ऐश्वर्यानन्दस्य हेमन्तनन्दस्य सहकुटुम्बानां చెప్పండి చీర ఇద్దామా చీర అమ్మవారికి అవును ఎప్పుడు కట్టిస్తారు వెళ్ళండి ఇటు నుంచి రండి క్లోజ్ చేసింది हेमन्तनन्दस्य सहकुटुम्बानां ब्रह्मर्षिगोत्रस्य अमरजित्नन्दस्य कल्याणनन्दस्य अक्षितलक्ष्मीनन्दस्य ऋतिकानन्दस्य सहकुटुम्बानां सनातनगोत्रस्य अशोकचरीनन्दस्य लक्ष्मीबाईनन्दस्य सन्तोषकुमारं श्रमज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियानन्दस्य स्वातिनन्दस्य सहकुटुम्बानां उपनीलगोत्रस्य अशोकयादवनन्दस्य रूपालीनन्दस्य कौशिकयादवनन्दस्य तुरलयादवनन्दस्य सहकुटुम्बानां सुवर्णसुभद्रस्य चंद्रमूर्तिनन्दस्य वैशरिणं सहकुटुम्बानां बालकुटुम्बस्य वेङ्कटरमणं वेङ्कटरमणारेणं श्रीदेवनं साईमनस्वनं साईमनोगानं सहकुटुम्बानां शिरसरगोत्रस्य नारायणानन्दस्य अन्नपूर्णानन्दस्य निजाङ्करानन्दस्य कृष्णादायनन्दस्य सहकुटुम्बानां बालकुटुम्बस्य कृष्णारेड्डस्य अमानन्दस्य साईप्रीतमरेड्डं सहकुटुम्बानां इरुकुनालगोत्रस्य शरचन्द्ररेड्डं सत्यानन्दस्य विकानशोभा भगवान् रेड्डस्य शोभानं सहकुटुम्बानां कृष्णालगोत्रस्य हर्षवर्धन रेड्डस्य मनीषानन्दस्य नरसिंहारायण हिन्दुमतिनं सहकुटुम्बानां साङ्ख्यानगोत्रस्य श्रीशरणन्दस्य विजयलक्ष्मणं श्रीकान्तं मनोषणं वर्णिकानं श्रीनन्दं श्रवन्तिकं सहस्रं सात्विकं सहकुटुम्बानां कश्यपगोत्रस्य मुखे जयसिंहं सूर्यनं विकासं अभिषेकं सहकुटुम्बं श्रीकुणालगोत्रस्य महिपालरेड्डस्य मन्दिरानन्दस्य यशवन्तरेड्डं कवितानं सहकुटुम्बं सौरसेनगोत्रस्य मनोचरिनन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजी वेङ्कटनं सहकुटुम्बं दामल्लगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनन्दस्य सहकुटुम्बानां अपारशगोत्रस्य वंशीकृष्णानन्दस्य हिमालयानन्दस्य सहकुटुम्बानां वैद्यराज महर्षिगोत्रस्य विजयकुमारनन्दस्य कल्याणनन्दस्य विष्णुराधिकानं युवान् सूर्यानं सहकुटुम्बानां विभृशट्टगोत्रस्य विकासनन्दस्य पावननन्दस्य लक्ष्मीकृष्णं वैभवानं सहकुटुम्बानां अक्षन्तगोत्रस्य भानुशङ्करनायकनन्दस्य अनितानायकनन्दस्य रवि आनन्दनायकनन्दस्य अनीशा नायकनन्दस्य सहकुटुम्बानां निवृपार्वत्रस्य मल्लेशनन्दस्य नागपणनन्दस्य परमेश्वरं साहित्यनं माधवनं सहकुटुम्बानां विपरगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मौनिकानन्दस्य ज्ञानचैतन्यानन्दस्य वेङ्कटरमणस्य श्यामनं सहकुटुम्बं चनकलगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य मनीश्वरं कार्तिकनन्दस्य मन्वेक्नन्दस्य रेडी राले ఇంకా మనం सहकुटुम्बानां पैरिपालगोत्रस्य बाबूरणं सेवकमं कृष्णकिरणं विनयकर्तिनं दीप्तिमलिनं कियानं गोहिरानं सहकुटुम्बानां पशुपनेलगोत्रस्य सत्यनारायणं चन्द्रकरणं नवीनकुमारं सुनीतानं सहर्षं दक्षिणानं सहकुटुम्बानां यालकुलगोत्रस्य मोहनरेड्डं ऋषिकेशरेड्डं सहकुटुम्बानां చెడుకునోళ్ళగోత్రస్య వేణుగోపాల్ రెడ్డన్యస్య ఉమాదేవినన్యస్య హర్షవర్ధన్ రెడ్డన్యస్య హరివర్ధన్ రెడ్డన్ సహకుటుంబానాం వసుపనేలగోత్రస్య శౌడసేనం స్వాధీనం సౌరసేనం సుబ్బారణస్య వెంకటరమణం సహకుటుంబానాం భారద్వాజగోత్రస్య పరిరామం తేషణం వెంకట శ్రీకాంతం సహకుటుంబానాం భారద్వాజగోత్రస్య పరిరామం తేషణం వెంకట శ్రీకాంతం కౌండిల్యగోత్రస్య ఫణికుమారన్యస్య नरेन्द्रगौंडन्यस्य अनितानन्दस्य कुशधरगौंडन्यस्य अतीशगौंडन्यस्य सुचरितानन्दस्य आदित्यगौंडन्यस्य ऋतिकानन्दस्य विनयकुमारगौंडन्यस्य अवन्तिकानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौंडन्यस्य राधिकानां सौम्यानां विजयसाईगौंडं द्राव्यानां सहकुटुम्बानां कौण्डिन्यगोत्रस्य नागभूषणं गौंडं स्वरूपिणं साहित्यं सङ्गीतगौंडं सहकुटुम्बानां
जगदाभरणगोत्रस्य वेङ्कटरमणमूर्तिनन्दि शरणनन्दि च फल्गुनं सहगमनं दक्षिण रामानुजगोत्रस्य संदीपनन्दि सहस्रानन्दि श्रेयांशरणं सहगमनं भास्करगोत्रस्य नागराजनन्दि च श्रीलतानन्दि शिवकुमारनन्दि च नागांशानन्दि च सहकुटुम्बानां रविकुलगोत्रस्य चन्द्रमौळिनन्दि च बकुला देवीनन्दि च पृथ्वीनं सुष्मं निर्वेणं सहगमनं नागस्य गोत्रस्य जन्मस्वरूपात्मनन्दि च प्रवालिनन्दयनं सहगमनं मिथुनकुलगोत्रस्य ईश्वररामनन्दि च सत्यवतीनन्दि च लोकेशनन्दि च नन्दितनं च गुरुचरणं मिहिरणं किशोरं श्रीरतं निखिलं निकितं गान्धिनं नीतु निधीश्वरं सहकुटुम्बानां अत्र आत्रेयगोत्रस्य सूर्यनारायणमूर्तिनं करुणश्रीणं सहकुटुम्बानां गौडनिगोत्रस्य काकराजनन्दि च सीतानन्दि च ऋत्विघ्नं सायरक्षितानं सहकुटुम्बानां उपनीलगोत्रस्य शिवशङ्कररेड्डं जोषणं साहित्यनं अविरणं सहगुणं दिलकरगोत्रस्य पवनकुमारं पद्मावतीनं किरणमेनं अद्भवती किरणमेनं साम्यनं सहगुणं वरिष्ठमहागोत्रस्य किरणकुमारं च प्रियङ्करं वीक्षितं जयरामनं सहगुणं दक्षिणमहागोत्रस्य शङ्करं च लक्ष्मीदेवीनं च मनोहरं भानुजनं भीरणं गौतमं सहगुणमानं आर्कण्डेयगोत्रस्य अच्युतरामं च सुवर्णनं संवेदनं चरितनं सहगुणमानं भारतगोत्रस्य सामशदीपनं शरदानं श्राव्यनं श्रीजां प्रभादेवीनं सहगुणमानं वसिष्ठमहाराजोत्रस्य साईदिनेशनं श्रावणं श्रीहानं सहगुणं मार्कण्डेयगोत्रस्य राममोहन वेङ्कटनं सतीशं प्रीतिनं सहगुणं छन्दकुलगोत्रस्य सन्तोषकुमारजनं वेङ्कटमानं सहगुणमानं गौतमश्रीगोत्रस्य भट्टाभि रामाचरणं च माधवनं सहगुणमानं भार्गवगोत्रस्य रविचन्द्रानं च रामानीरानं सहगुणमानं नात्रेयगोत्रस्य गेयं वंशनं च लक्ष्मीदिव्यलक्ष्मीरक्षणं सहगुणमानं नेजुरगोत्रस्य रवीन्द्रनाथरेड्डं सुबहनिहारकरणं कार्तिकेयं नागरकरणं नागलक्ष्मणं सहगुणमानं कश्यपऋषिगोत्रस्य विजयनं सहगुणमानं कश्यपऋषिगोत्रस्य प्रवीणकुमारं च मानस ऋत्विघ्नं मानसिनं सहगुणमानं मुत्यम्बेगोत्रस्य तोजनीभायनान्दि च भाग्यानं श्रीनिवासनं कवितानं सिद्धार्थनं सहस्रनं सहगुणं सौन्दर्यगोत्रस्य इन्दिराबायनान्दि च मोहनशिवकुमारं श्रुतिनं अभिषेकं सहगुणमानं पुरीगोत्रस्य राजेन्द्रनं निर्मलं नितीशं गणेशं सहगुणमानं कुरसालगोत्रस्य अभिषेकं रेणुकनं अदित्यं डियांशं सहगुणमानं भारतगोत्रस्य दत्तिशं उमानं विनायकं सहगुणमानं मार्कण्डेयगोत्रस्य श्रीकान्तां च महेश्वरनं अखिलं अवश्यं सहगुणं मार्कण्डेयगोत्रस्य सौरभगोत्रस्य विश्वनाथ प्रताप यादवानन्दि च सदनानन्दि च श्रेयांश यादवानन्दि च निधिः यादवानं सहगुणमानं पद्मनाभगोत्रस्य अशोककुमार शरदनं अलीखं विजयानं विजयानं श्रीजानं सहगुणमानं पाण्डवगोत्रस्य बालकृष्णानन्दि च मञ्जुलानन्दि च नीरदानं तेजस्विनं मेधस्विनं देवांशं सहगुणमानं बडगुरुक्षेत्रस्य सत्यवती देवीनन्दि च फणिकुमारं श्रीगौरणं निष्कणं अर्जुनं पारसरथिनं च रमेशं वीरानं सहगुणं जोगर्गोत्रस्य धियानन्दं च वरदक्षिणं च वाणिच नन्दनन्दि च नागार्जुयादनं सहगुणमानं पुलमालगोत्रस्य रोशनन्दि च इन्दुनन्दि च अक्षतानं च निष्ठानं सहगुणमानं कन्नूरगोत्रस्य साईकिरणं च प्रतिपानि षण्मुखनन्दनं सहगुणमानं भूजलगोत्रस्य नरसिंहानन्दि च विजयलक्ष्मणं चन्द्रशेखरं यतनं सहगुणमानं भूजलगोत्रस्य गीतश्रीनन्दि च अयं चन्द्राजनं पुनर्गमनं सहगुणमानं भारतगोत्रस्य रतनबालनन्दि च सन्ध्यारण्यं च ईश्वरं अक्षतानं कार्तिकेयरत्नं सहगुणं जलदिनगोत्रस्य शङ्करं शोभारण्यं शिवकुमारन्दि च राधिकानन्दि च गायत्रीनं महेश्वरं श्रीयानं सहगुणमानं कौलिनिगोत्रस्य श्रीरामगौडनन्दि च राणीनन्दि च अरुणकुमारनन्दि च निकितानन्दि च हर्षवर्धननन्दि च सहगुणं चन्द्रपालगोत्रस्य हरिप्रसादरेड्डनन्दि च ज्योतिनन्दि च जितेन्द्रप्रसादरेड्डनन्दि च विनयप्रसादरेड्डनन्दि च लक्ष्मीनं सहगुणमानं परशुरामगोत्रस्य जयकुमारं च लतदेवनं आरुद्रनं हरियनं सहगुणमानं कौलिनिगोत्रस्य वासुगौडनन्दि च काव्यनं प्रणविनं ज्येष्ठनं सहगुणमानं आरुद्रगोत्रस्य हनुमन्तरानन्दि च लक्ष्मीनन्दि च पार्थानं स्वातिं लुप्तिनं आदित्यनं सहगुणमानं सनातनगोत्रस्य रघुचारिनन्दि च लावण्यनं दीपकं पवनं चन्दुचारिणं सहगुणं सनातनगोत्रस्य लोकाश्रीनन्दि च अरुणनन्दि च विनरानन्दि च जयमानन्दि च सहगुणमानं पुनर्गोत्रस्य कोटेश्वर रावणन्दि च शेषकुमारिनन्दि च वेङ्कटसायिनं रचितानं सहगुणं गैरीगोत्रस्य सञ्जयनं ललितं च भास्करं सहगुणमानं आलकैगोत्रस्य सोमयं रूपादेवीनं शरणेन नितीशं इंडीशनं सहगुणमानं शिवगोत्रस्य सायकिरणं हेमलतनं शैलजनं पद्मनं सहगुणमानं मधुरपालगोत्रस्य सुधाकरणं सर्वोदनन्दि च वंशीकृष्णनन्दि च हरिविद्यानं स्वरावेदिनं मयूरखानं सहगुणमानं गङ्गोत्रोगोत्रस्य वरुणकुमाररेड्डनन्दि च पुष्पानन्दि च तन्मिहानन्दि च मदनमोहनरेड्डिनन्दि च भूलक्ष्मीदेवीनं सहगुणमानं कौलिनिगोत्रस्य धनचक्रमोहनन्दि च राजेश्वरीनन्दि च हर्षवर्धनमानं सहगुणं जनार्दनगोत्रस्य सिद्धार्थनन्दि च प्रियदर्शनन्दि च शोभारणं सहगुणमानं मदनगोत्रस्य रामगोपालरेड्डनन्दि च श्रावणनन्दि च गोवर्धनरेड्डं विजयलक्ष्मणं सहगुणमानं मार्कण्डेयगोत्रस्य वेणुगोपालं बाणेश्वरं मिलितं दत्तशनं सहगुणमानं कुमारगोत्रस्य अच्युतरेड्डनन्दि च पद्मानन्दि च राजेश्वरी नम्रतानं सहगुणमानं बेलवारगोत्रस्य रविशङ्करनन्दि च रजनीनन्दि च उमामहेश्वरनन्दि च विजयलक्ष्मणं सहगुणमानं वसिष्ठगोत्रस्य विश्वनाथ रवीन्द्रनन्दि च
निर्माणं नवीनं सहकुर्मः भारतगोत्रस्य मधुनारायण निखिलं सहकुर्मः कार्तिकगोत्रस्य रमादेवीनां च मनोदयान्विष्य सूर्यारावणान्विष्य सहकुटुम्बानां कवणीनिगोत्रस्य श्रीहरिहर भास्कर पल्लामराजशर्मान्विष्य मीनाक्षीदेवनं देयश्रणं सहकुर्मः डङ्गुडोलवर्गस्य सन्तोषिण्डन्विष्य उषश्रीणन्विष्य कंठनेरटं च प्रजतिरटं सहकुटुम्बानां कवणीनिगोत्रस्य वासुदेवनं सहितं दीपं कीर्तनं सावित्रिनं सहकुटुम्बानां मनोगोलवर्गस्य वीरप्रवीण चित्तनं महाराष्ट्र निर्वाणं सहकुटुम्बानां चौगोत्रस्य सेन्थिलकुमारं शल्लानं सूर्यकुमारं कार्तिकेयनं सहकुटुम्बानां नागेन्द्रमाक्षर रञ्जितकुमारं दिशा मनीषनं त्रिङ्गानं दीपनं त्रिगुणं गौतमकुमारं सहकुटुम्बानां गौतमसमुद्रस्य फणिकुमारं सौजन्यानं च वेङ्कटनागरतेशनं सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रं सुरेखानान्यस्य शिवरानक्षत्रसन्मान्यस्य श्रुतिना बालाजितं कलावतनं सहकुटुम्बनिरञ्जयपुत्रस्य वीरवेङ्कटसत्यनारायणवर्मनान्यस्य वाणिनन्यस्य सृजनवर्मानान्यस्य लक्ष्मीश्रुतिनमयानं ऋषीनं सहकुटुम्बानां वरिष्ठवर्गस्य वेङ्कटसामराजनान्यस्य शिल्पानां देयामर्जनं सहकुटुम्बं देवसर्वस्य जगन्मोहनदासन्यस्य भावनं जयमानसां भारतं सहकुटुम्बं राजेन्द्रस्य श्रीकल्याणन्यस्य सोदारणं श्रीवैष्णवं सहकुटुम्बं जगन्नाथभद्रस्य अश्वनिरेड्डन्यस्य पावनेनन्यस्य ईल्डेड्डन्यस्य प्रियांशेट्टन् सहकुटुम्बं बेदरवत्रस्य राकेशं सहकुटुम्बं कोणार्वत्रस्य दुर्गाप्रसन्नस्य सुब्रह्मण्यस्य यशवन्तकुमारस्य श्यामिका गौरीप्रियाणां सहकुटुम्बानां सुवर्णदेवत्रस्य अग्निमित्राणां श्रीकृतिनां महर्षं ज्ञानस्य वर्तमानां सहकुटुम्बानां परिकिगोत्रस्य कुमारं भवनीतानां गुणार्जनं गुणवर्धनं सहकुटुम्बं परिकिगोत्रस्य अनिलकुमारस्य चन्द्रकराणं त्रिपुरगोत्रस्य मोहनरेड्डन्यस्य सीतारामस्य श्रीरामनेत्रन्यस्य श्रीलक्ष्मणन्यस्य राजारेड्डिनां सहकुटुम्बं कमण्डगोत्रस्य रङ्गीगोणंस्य मङ्गम्मनं सैरङ्गोणं चलसेनं सहकुटुम्बं सिंहचट्टगोत्रस्य वेङ्कटगुरुचरं कार्तिकनान्यस्य मधुरिमानान्यस्य महालक्ष्मीस्य चतुर्थीनान्यस्य श्रीनिवासरावणान्यस्य सत्यवतीनान्यस्य सहकुटुम्बानां काप्रवेणगोत्रस्य राधेयानान्यस्य अंजम्मानान्यस्य कृष्णानान्यस्य गंगावाणीनान्यस्य श्रीकान्तान्यस्य मदनं ज्योत्सानं सहकुटुम्बानां पशिकामगोत्रस्य राधाकृष्णान्यस्य मदनं दीपकनां वैश्रवणं वेङ्कटवनं नीलनं सहकुटुम्बानां पशुपुरेटगोत्रस्य श्रीकान्तान्यस्य ममतानन्द श्रीयानं मुकुन्द्रं अनुराधानं सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीनिवासराजनान्यस्य कृष्णकुमारिणान्यस्य ऋषिकेशान्यस्य श्रीलक्ष्मीनं नवीनं अभिज्ञानं सहकुटुम्बानां रेचलगोत्रस्य चन्द्रशेखरेड्डन्यस्य माधुरीनान्यस्य साईकृष्णारेड्डं वज्रम्मानं सहकुटुम्बानां भारतीगोत्रस्य पुल्लयनान्यस्य हेमरतनं सिद्धार्थेन्द्रस्य भार्गवनान्यस्य चारुहासिनान्यस्य सुरतेजनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगोणं रैतनान्यस्य हर्षवर्धनान्यस्य प्रेरणं सहकुटुम्बं प्रभाकरेड्डन्यस्य वानश्रीनान्यस्य नागेश्वरपेट्टं सहकुटुम्बं कौण्डिन्यगोत्रस्य नरसिंहानान्यस्य सुगतलक्ष्मी गीतानं वेदानं आराध्यनं सहकुटुम्बानां पुरीगोत्रगोत्रस्य दल्ल वेङ्कटेश्वरनान्यस्य वेङ्कटरत्न नवेशं सहकुटुम्बं चेतट्टगोत्र सनातनगोत्रस्य श्रीनिवासनान्यस्य पूर्णरावणनान्यस्य सहकुटुम्बानां बलिशेखरगोत्रस्य वेङ्कटेश्वरनान्यस्य लक्ष्मीनान्यस्य वेङ्कटसायिचैतन्यं सहकुटुम्बं मराठगोत्रस्य विजयकुमारनान्यस्य नागलक्ष्मीनान्यस्य सन्तोषकुमारनान्यस्य अनुषनान्यस्य सान्वीनान्यस्य श्रेयानां सायकिनां राजेश्वरं सहकुटुम्बानां गुण्डगोत्रस्य नागराजनस्य कृष्णवेदानस्य वेदिनं अखिलं जगन्नाथं सहकुटुम्बानां गिरिराजगोत्रस्य श्रीनिवासानन्दनक्षत्रम् आदित्यनं पापसर्गनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य सुनीलान्यस्य श्रीकरणं निरञ्जन संजनं सहकुटुम्बं विघ्नेश्वरस्य विजयगोपालस्य लक्ष्मीकुमारं जगच्चनानं नासन सिद्धान्त जयचन्द्रनं सहकुटुम्बस्य सुकेशसूर्यगोत्रस्य नागभूषणं नन्दस्य ललितानन्दस्य वीरेन्द्रनान्यस्य कुमारश्रीनान्यस्य आश्रितनान्यस्य अनीशान्यस्य आद्यानमयानस्य सहकुटुम्बं देवगोत्रस्य कुमारबाबुनान्यस्य प्रशान्तिनान्यस्य यजुर्वेदकुमारनान्यस्य वेङ्कटरमणान्यस्य आनन्दमनं सहकुटुम्बं सङ्गमगोत्रस्य मधुसूदनान्यस्य पद्मावतनान्यस्य हरिप्रसादनान्यस्य मञ्जुलानान्यस्य गगनानान्यस्य चन्द्रप्रकाशनजरुणदेवशनं सहकुटुम्बानां बहिर्पालगोत्रस्य अमरेन्द्ररेड्डान्यस्य लिङ्गारेड्डान्यस्य वसुमतीनान्यस्य विजयभास्करेड्डान्यस्य हरिप्रियानान्यस्य तन्वीरेड्डिनान्यस्य मन्वीरेड्डिनां सहकुटुम्बं यनिशट्टगोत्रस्य किरणकुमारनान्यस्य माधवीनान्यस्य सोमायातनान्यस्य लिङ्गानां सुभद्राणां सहकुटुम्बानां राजारगोत्रस्य लिङ्गमनान्यस्य लावणीनान्यस्य सञ्जनानान्यस्य मणिहासनं सहकुटुम्बानां चण्डेश्वरगोत्रस्य विवेकानन्दनान्यस्य लीलावतनान्यस्य विक्रान्तनान्यस्य पद्मिनीनान्यस्य मनस्यनं महर्षिलं सहकुटुम्बानां वेणुगोत्रस्य माधवेनं सहकुटुम्बं दराडिगोत्रस्य शेखरं सरलितं तीर्थं सहकुटुम्बानां अखिलं मातृगोत्रस्य राजेश्वरनान्यस्य पुष्पानान्यस्य अभिषेकनान्यस्य श्रुतिप्रियानं सहकुटुम्बानां मातृश्वरगोत्रस्य वेङ्कटगोपालकृष्णमूर्तिनान्यस्य सत्यबालसुन्दरिनान्यस्य वेङ्कटसूर्य अच्युतरामसुकारानान्यस्य लीलाहरिप्रियानं सहकुटुम्बं मार्कण्डेयगोत्रस्य श्रीनिवासनान्यस्य मालतीनान्यस्य रश्मिकानं सहकुटुम्बं पशुनीलगोत्रस्य साईनाथनान्यस्य माधवीनं सहकुटुम्बं रामगोत्रस्य धर्मेन्द्रनान्यस्य शोभानान्यस्य हर्षदनान्यस्य राधिकानान्यस्य सहकुटुम्बानां मैरिपालगोत्रस्य भरतै कृष्णानान्यस्य वेङ्कटरमणानान्यस्य दुर्गालक्ष्मीनान्यस्य मणिकण्ठानान्यस्य नागलक्ष्मीनां सहकुटुम्बानां भार्गवश्वरस्य हम्पीकृष्णानन्दस्य ललितानं सहकुटुम्बानां कातुर्यस्य भट्टाभि रामानन्दस्य बालसरस्वतीनान्यस्य रविकुमारान्यस्य लक्ष्मीनान्यस्य आदित्यरामनं सहकुटुम्बं यजतगोत्रस्य
नरसिंहनंदिस्य ललितानंदिस्य वरुणकुमारनंदिस्य तरुणनंदिस्य वन्दनानं सहगमनं अक्षन्तरगोत्रस्य सुब्रह्मण्यं च पल्लवनं रमेशं सजनं सहगमनागोत्रस्य श्रीनिवासन दिव्यानां वरदीनं सहगमनं चण्डेश्वरगोत्रस्य अशोकनंदिस्य प्रेमलतानंदिस्य राहुलनंदिस्य राकेशनंदिस्य श्यामरावनंदिस्य निर्मलाकुमारनंदिस्य दिवाकरनंदिस्य अनितानं सहगमनं महेश्वरगोत्रस्य रमेशकुमारनंदिस्य सुवर्णानंदिस्य कार्तिकनं सहगमनं सुमेन्द्रगोत्रस्य कृष्णयनंदिस्य निर्मलानंदिस्य शिवाननं सहगमनं आदिरेशगोत्रस्य आदित्यनंदिस्य निहारिकानं सहगमनं चेगोत्रगोत्रस्य श्रीधररेड्डिनंदिस्य प्रसन्नलक्ष्मीनंदिस्य संतोषरेड्डिनंदिस्य दियेशरेड्डिनंदिस्य सहगमनं सुरगोत्रस्य महेन्द्रयादवनंदिस्य कुमारअनिनंदिस्य स्नेहानंदिस्य साईशरणंदिस्य अनुष्टनंदिस्य मल्लिकार्जुनं पद्मनं सहगमनं कौशिकगोत्रस्य लोककुमार संकेतकुमारनंदिस्य हिमानीनंदिस्य प्रियांशनंदिस्य सहगमनं श्रीवत्सगोत्रस्य सूर्यकुमारनंदिस्य उषानंदिस्य महातीनं सन्दीपनं सहगमनं धनाधनगोत्रस्य बालायनंदिस्य जनाभावनंदिस्य आनन्दनंदिस्य सौजन्यनंदिस्य तनुश्रीलक्ष्मीनंदिस्य नवमिका श्रीलक्ष्मीनं सहगमनं वेदसगोत्रस्य रामकृष्णनंदिस्य सीतालक्ष्मीनंदिस्य श्रीलक्ष्मीनंदिस्य अन्नपूर्णानंदिस्य सहगमनं आर्यपालगोत्रस्य वेंकटस्वामीनंदिस्य पद्मावतीनंदिस्य नित्यश्रीनंदिस्य आदित्यनंदिस्य संयमन वेंकप्पनं सहगमनं अनन्तविश्वस्य रतननंदिस्य राजेश्वरनं सहगमनं अक्षन्तरगोत्रस्य नरसिंहरावनंदिस्य स्वप्नानंदिस्य लक्ष्मीकान्तनंदिस्य हेमन्तनंदिस्य लक्ष्मीनंदिस्य साईशारदानंदिस्य सहकुटुम्बनं सनातनगोत्र वेंकटेश्वरगोत्रस्य वेंकटरेड्डिनंदिस्य श्रीदेवीनंदिस्य मन्वितानं सहकुटुम्बनं जयचन्द्रगोत्रस्य राघवेश्वररावनंदिस्य रमादेवीनंदिस्य नवीक्षणं जयादेवं रविनागशैशनं कपिचक्रगोत्रस्य वेदमाधवनंदिस्य मोहिनीचन्द्रनंदिस्य नित्यसाईश्रीनं जयप्रसाईश्रीनं सहकुटुम्बनं अनन्तविश्वगोत्रस्य श्रीनिवासनंदिस्य मंजुलानंदिस्य साईकृष्णनं सखिलनं सहकुटुम्बनं कश्यपविश्वगोत्रस्य निखिलनंदिस्य अमोषानंदिस्य सहकुटुम्बनं पालकोडगोत्रस्य महेन्द्ररेड्डिनं गीतानंदिस्य ऋषिकरेड्डिनं सहकुटुम्बनं चण्डोजोत्रस्य रविनाथ अधिकानं अविनाशं विधानलक्ष्मीनं सहकुटुम्बनं जयगोत्रस्य शङ्करराजनंदिस्य शरदानंदिस्य ओंकारनंदिस्य शिवानिनं सहकुटुम्बनं वणिकरगोत्रस्य वेंकटनारायणनंदिस्य अतिसावित्रीनंदिस्य यतिरा श्रीनिवासनंदिस्य मोहिनीनं सहकुटुम्बनं पैडिपालगोत्रस्य कोटवीर वेंकटसत्यनारायणनंदिस्य श्रीलक्ष्मीनंदिस्य साईदुर्गाप्रसादनंदिस्य वेंकटतेजानं सहकुटुम्बनं नागेश्वरगोत्रस्य श्रीनिवासनंदिस्य स्वातिराणीनंदिस्य ऋषिकानंदिस्य हर्षिकानंदिस्य सहकुटुम्बनं सत्यग्रमणेश्वरस्य भानुप्रकाशनंदिस्य नागरेखानंदिस्य योगांशरणंदिस्य पाण्डुनंदिस्य भाग्यमानं सहकुटुम्बनं नक्षत्रगोत्रस्य विश्वजन सत्यमानं श्यामकुमारं जयकुमारं पार्थिनं सहकुटुम्बनं गायत्रीगोत्रस्य श्रीनिवासनंदिस्य वसन्तनंदिस्य निहितं नितिञ्जनं सहकुटुम्बनं गणापरगोत्रस्य सैलुनंदिस्य लक्ष्मीनंदिस्य हेमन्तप्रसादनंदिस्य नंदिनं जयगिरिधरं संगीतनं सहकुटुम्बनं कमलिनिगोत्रस्य पारिजातनंदिस्य वेंकटेशनं मल्लिनी लक्ष्मीप्रसन्नं सहकुटुम्बनं बस्परगोत्रस्य भक्तनाथं नागेशनं नितिनं सहकुटुम्बनं आदिरेशगोत्रस्य वेंकटगोपालकृष्णमूर्तिनंदिस्य सत्यबालसुन्दरनंदिस्य वेंकटसूर्य अक्षरांशुवरनंदिस्य लीलाहरिपनं सहकुटुम्बनं कमलिनिगोत्रस्य वेंकटकृष्णवेन्दनंदिस्य अंजनी विजयकृष्णकुमारनंदिस्य विष्णुतेज कार्तिकनं सहकुटुम्बनं कमलिनिगोत्रस्य प्रदीपनं पद्मदेवं मासिन्दनं बालमहितं सहकुटुम्बनं यज्ञमानगोत्रस्य विनाशमर्जनं सहकुटुम्बनं उपनिगोत्रस्य राजेन्द्रनंदिस्य अर्चननंदिस्य मिहिरनं ओंकारनं सहकुटुम्बनं अंतकुलगोत्रस्य योगेशनंदिस्य वंशीधरनंदिस्य साईनाथनंदिस्य सहकुटुम्बनं श्री भगवदाग्नेय भगवत्प्रीत्यर्थं सायंदेवी पोषणयोदा पूजां करिष्यवं ध्यानं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणमस्ते श्रीमात्मनः ध्यायामि ध्यानमर्पयामि आवाहयामि सिंहासनार्थम् अक्षतां समर्पयामि पादयोः पाद्यं हस्तयोः अर्घ्यं मुखे आसने कृतोर्य सानं वस्त्रार्थं पुष्पं समर्पयामि यज्ञोपवेतार्थम् अलङ्करणार्थम् अक्षतां नप्यं नानाविध परिमलपत्रपुष्पपूजां करिष्ये ॐ ॐ जातवेदस्य च नवामसोममराति यतोऽनुदहाति वेदः तनः परिषद् दुर्गानि विश्वा नावेवसन्दं दरितात्यग्निहेतामग्निमर्मान्तमसाद्यन्तेन वैरोचने कर्मफले चतुष्टां दुर्गां देवी कुन्दरामहं प्रपद्ये ततरसि तरसे नमः अग्नेत्तं वारयानं यो अस्मान् स्वस्य दुर्गान् विश्वाः वसुपतिरेवाहोरारा पूर्वे अवात्वाकायतां यायसंयोः विश्वानो दुर्गः जातवेदस्यन्दन्न नाम दरितादिपरिषि अग्ने अत्रिवन्मनसाधना नमोऽस्माकं भूतविदधनूनाः प्रथमाद्यगुन्दहमानमुग्रमग्निगुं हवेम परमास्वस्तादूतनः परिदुर्गान् विश्वाक्षामद्देवो अधिदरिदात्यग्निः प्रथमशिखमेड्योद्वरेषु धनाच्च होतानव्यशितुच्छि स्वञ्चाग्निजनं विप्रेस्व नव्यन्यसोपगमाय दश्वा भोगिरदृष्टमय्यो निषक्यन्तवेन्द्रविष्णुम् अनुदञ्जलेमानाकस्य पृष्ठामहितं वदानो वैष्णवीं लोक इहमादयन्तां गात्यायनाय विद्महे कन्याकुमारी धर्मो विद्युत्प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः
नानाविध परिमलपत्रपुष्पपूजां समर्पयामि धूपम् धूपोऽयं प्रतिगतं धूपमाग्रापयामि साक्षात् देवन्दस्य नैवेद्यम् वत्सवितवरेण्यं भर्गो देवस्य धीमहि समानस्य मध्यमद्यपानं हस्तप्रक्षाल्यं पादप्रक्षाल्यं शुद्ध आचमनेन ताम्बूलालं मध्यं नृत्यं कर्पूरं नीराजनम् ओम सम्राजं जविराजं शुद्धात्मनीयं समर्पयामि मंत्रपुष्पं राजाधिराजाय प्रथयलायने नमो वयं वै श्रवणाय कुर्महे त्वयं कामाय मश्चं कामेश्वरो वै सर्वनोदधाधोकुबेराय वैश्वनाय महाराजाय नमः ओं तद्ब्रह्मा ओं तद्वायुः ओं तदात्मा ओं तत्सत्यम् ओं तत्सर्वम् ओं तत्पुरोर्नमन्दश्चरति भूतेषु गुहायां विश्वमूर्तिशत्वं यज्ञस्वं वयत्कारस्वमिन्द्रस्वं रुद्रस्वं विष्णुस्वं ब्रह्मस्वं प्रजापतिसमृतं ब्रह्मभूर्भुवस्वं ईशानसर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिब्रह्मणोऽधिपतिब्रह्मा शिवो मे अस्तु सदा शिवं वेदोक्त सुवर्ण दिव्यमन्त्रपुष्पं प्रदक्षिण नमस्कार साष्टांग नमस्कार अपराध नमस्कार पूजां समर्पयामि।